द्वादश मासीया श्रीमद्भागवतानुसन्धानम् इत्याख्या कार्यशाला प्रचाल्यमाना अस्ति। प्रतिमासं 5 दिवसेषु प्रचाल्यमानायाम् अस्यां कार्यशालायां वयं सर्वे भागग्राहिणः स्मः। अस्माभिः पूर्वमेव उद्घोषणा कृता आसीत्, देशस्य नानाभागेषु विद्यमानाः नैके विद्वांसः अत्र व्याख्यानं कुर्वन्ति इति। तदनुसारम् अद्य अन्तर्जालमञ्चे समुपस्थिताः डॉक्टर नारायण पूजार महोदयवर्याः एते राष्ट्रीय संस्कृत विश्वविद्यालये द्वैत वेदांत विभागे सहाचार्याः विराजन्ते। एतेषां मार्गदर्शने नैके छात्राः विद्यावारिधिं प्राप्तवन्तः, अर्थात PhD प्राप्तवन्तः। अपि च पुराणानां विषये एतैः नैके प्रबन्धाः तत्र तत्र पत्रिकासु प्रकाशिताश्च। प्रायः मन्ये बहवः छात्राः पुराणानां विषये एव कृतविद्यावारिधयः सन्ति। तत्तादृशाः अस्माकं सौभाग्येन अद्य समुपस्थिताः। अपि च अंशमेकम् अस्मिन् सन्दर्भे भवतां समेषां पुरतः आवेदयितुम् इच्छामि यत् दक्षिणभारते विष्णुतीर्थाः इति प्रसिद्धाः यतयः सन्ति, यतयः आसन्। 17तमे शतमाने ते विराजमाना आसन्। नैके ग्रन्थाः विष्णुतीर्थवर्यैः विरचिताः अद्यापि समुपलभ्यन्ते। तैश्च विष्णुतीर्थैः श्रीमद्भागवत सारोद्धारः इति कश्चन ग्रन्थः विरचितः अस्ति। अस्य ग्रन्थस्य वैशिष्ट्यम् एतदस्ति, श्रीमद्भागवते कानिचन एव पद्यानि एतैः स्वीकृत्य तत्र यया रीत्या येन च पौर्वापर्येण श्रीमद्भागवते तानि पद्यानि विराजन्ते, ततः विभिन्नया रीत्या संयोज्य कश्चन ग्रन्थः श्रीमद्भागवत सारोद्धारः इति ग्रन्थः विरचितः। तत्र केवलं 6,300 श्लोकाः विराजन्ते। अपि च 30 परिच्छेदाः सन्ति। तत्र श्री विष्णुतीर्थवर्यस्य इदम् ऐदम्पर्यम् अस्ति यत् यदि कश्चन भावुकः पुरुषः अस्ति, सः एकस्मिन्नेव मासे एकैकस्मिन् दिने यदि एकैकं प्रकरणं सः अध्येति तर्हि एकस्मिन्नेव मासे समग्रस्य श्रीमद्भागवत पुराणस्य सारं सः जानीयात्। अपि च 6,300 श्लोकाः एव तैः स्वीकृताः। यदि एकैकस्मिन् दिवसे एकैकं पद्यं जिज्ञासुः अध्येति तर्हि सः समग्रे एकस्मिन् संवत्सरे श्रीमद्भागवतस्य सारम् अधीयात् इति अभिप्रायेण विष्णुतीर्थाः श्रीमद्भागवत सारोद्धारः इति कंचन विशिष्टं ग्रन्थं विरचितवन्तः। अतः तेषाम् अतीव विशिष्टं स्थानं विराजते दक्षिणभारते, अपि च तैः विरचितस्य अस्य ग्रन्थरत्नस्य च। किमर्थम् एतां कथां श्रावयामि इति भवतां मनसि काचन जिज्ञासा
अवश्यं समुदेति। किन्तु अत्र एतद् आवेदयितुम् इच्छामि, ये विष्णुतीर्थाः आसन् तेषां यत् वृन्दावनम् अस्ति तस्य समाराधकानां पूजाकर्तॄणां सद्वंशे समुत्पन्नाः एते नारायणमहोदयवर्याः। अतः एव एतेषां नाम्ना साकं पूजार् इति उपनामापि विराजते, यतः एते तादृशानां महानुभावानां सन्यासिवर्याणां पूजकाः इति कारणेन। अतः एव मन्ये एतेषाम् एतादृशं वैदुष्यं एतेषु विराजते इति। अपि च कंचन अंशम् आवेद्य अहं स्वागतीकृत्य विरमामि। श्रीमद्भागवतानुसन्धानम् इति शीर्षकेण अस्माभिः 12 मासीया इयं कार्यशाला आयोजिता अस्ति। अस्याः कार्यशालायाः अन्ते काचन पत्रिका प्रकाशनीया इति अस्माकं मनसि अस्ति। ये अत्र प्रतिदिनं स्व उपस्थित्या श्रीमद्भागवतस्य अनुसन्धानं कुर्वन्ति, श्रीमद्भागवतं पठन्ति, तैः विरचितानां प्रबन्धानां संग्रहरूपेण नूतना काचन पत्रिका श्रीमद्भागवतानुसन्धानम् इति नाम्ना एव लोकार्पणं क्रियते। तदपि 12 सत्रे अन्तिमे मासे अन्तिमे दिवसे तस्य प्रकाशनं भवति, लोकार्पणं भवति। तत्र ये अत्र प्रतिदिनम् आगत्य अध्ययनं कुर्वन्ति, अनुसन्धानं कुर्वन्ति, तेषां प्रबन्धाः एव तत्र भवेयुः। श्रीमद्भागवत सम्बद्धाः विषयाः एव तत्र भवेयुः। संस्कृत भाषया लेखः लेखनीयः भवति। अतः भवतां समेषाम् अयं स्वर्णमयः अवसरः इति अहं भावयामि। तेषां प्रबन्धानां लेखनाय एतादृशानि व्याख्यानानि अस्माकं कृते महते उपकाराय कल्पन्ते। श्रीमद्भागवत पुराणं तस्य कथाः प्रायः 12 मासीय कार्यशालायाः अनन्तरं भवन्तः सर्वेपि जानन्त्येव। किन्तु श्रीमद्भागवतस्य याः कथाः सन्ति तेषां विभिन्नया दृष्ट्या कथं वा अस्माभिः अवलोकनं कर्तव्यम् इत्यंशम् आदाय प्रबन्धाः तत्र अन्ते प्रकाश्यमाने ग्रन्थरत्ने भवतां प्रबन्धाः ये श्रेष्ठाः प्रबन्धाः भवन्ति ते विद्वद्भिः चिताः भवन्ति। तादृशान् प्रबन्धान् संगृह्य एकं ग्रन्थरत्नम् अग्रे पश्चात् अस्माभिः अन्तिमे मासे प्रकाश्यते। अतः एतादृशानि व्याख्यानानि महते उपकाराय कल्पन्ते इति कारणेन एतादृशानि व्याख्यानानि अस्माभिः आयोजितानि सन्ति। एतेषाम् उपकारं लाभं भवन्तः सर्वे भजन्ताम् इति अहम् आशासे। अपि च इदानीम् अस्य व्याख्यानस्य ये मुख्यवक्तारः सन्ति तानहं साष्टाङ्गपादं प्रणिपत्य अनुरुन्धे भवतां विशिष्टव्याख्यानेन अस्मान् सर्वान् समनुगृह्णन्तु नारायण पूजार् महोदयवर्याः इति। ध्वनिः श्रूयते खलु? आम श्रूयते। नारायण महोदय आरभामि।
धनञ्जयाचार्यः हाँ आरभामि। हाँ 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 अवश्यम् अवश्यम्। श्रीगुरुभ्यो नमः। हरिः ओम्। नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रतयाय देहिनाम् अन्तर्ध्रुवायानुपलभ्य वर्त्मने भूयो नमः सद्वृजिनच्छिदे सताम् असम्भवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानामनुमृग्यदाशुषे श्रीमल्लक्ष्मीनृसिंहस्य धियं दिशतु मे नखः स्वभक्ताभीष्टदानाय समुपात्तदशात् आचार्यः पवनोऽस्माकम् आचार्याणि च भारती देवो नारायणश्रीशः देवी मङ्गलदेवता आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। वेद वेदांत अध्ययन शोध संस्थया तथा संस्कृत भारती उत्तर क्षेत्र जनयोः परस्पर सहयोगेन संयोजितः अयं कार्यक्रमः सुदीर्घः अयं कार्यक्रमस्य व्याप्तिः अत्यन्तं दीर्घा विद्यते। 12 मासात्मकः अयं कार्यक्रमः। प्रतिमासमपि 5 दिनानि यावत् भागवत पुराणम् अधिकृत्य चिन्तनम् अत्र प्रवर्तते इति अभिनन्दनार्हः अयं कार्यक्रमः। निदेशकमहाभागैः धनञ्जयाचार्यैः अपि च संस्कृतभारती कार्यकर्तृभिः उत्तरक्षेत्रीय संस्कृतभारती कार्यकर्तृभिः समायोजिता इति ते सर्वेपि अभिनन्दनीयाः। तत्र किमपि कश्चन अवकाशः कल्पितः इति कृत्वा तेषां समेषामपि कृतज्ञताम् आदौ अहं यथोक्तं धनञ्जयाचार्यैः श्रीमद्भागवत सारोद्धारकृताम् अरण्यकाचार्याणां तैः उक्तं तीर्थाः इति तेषाम् अन्वर्थं नाम भवति अरण्यकाचार्याः। ये अरण्यवासिनः सन्तः अवधूतचर्यया स्वकीयं जीवनं यापितवन्तः इति कृत्वा अवधूतशिरोमणिः अरण्यकाचार्यः इति देशः। तैः भागवत सारोद्धारनामकः यः ग्रन्थः विरचितः, ग्रन्थे तस्मिन् 30 प्रकरणानि सन्ति इति भवन्तः इदानीं तैः उक्तं। तत्र भागवतस्य जीवनोपयोगित्वं कथं स्यात्, जीवने भागवत अनुसन्धानं कर्तुं वयं कथं शक्नुमः, कथं वा भागवतस्य अध्ययनं करणीयं। केवलं कथाश्रवणेन कालयापनेन किमपि प्रयोजनं नास्ति। जीवने तस्य अन्वयनं भवेत्। तदन्वयनं कथं भवति इति मार्गः प्रदर्शितः श्रीमद्भागवत सारोद्धारे। अस्तु, यदि शक्यते अग्रे कदाचित् सारोद्धारम् अधिकृत्यापि एकं तत्र उपन्यासं धनञ्जयाचार्याः आयोजयन्ति। अद्य तु पूर्वनिश्चितरूपेण
मया पुराणानां विषये किञ्चित् आदौ वक्तव्यम् इति सङ्कल्पितमस्ति। अतः पुराणानि अधिकृत्य कथं वा चिन्तनम् अस्माभिः कर्तव्यं भवति, वैज्ञानिकी दृष्टिः अथवा वैचारिकी दृष्टिः, ग्रन्थस्य एकस्य अध्ययनं कथं कर्तव्यम् इत्यत्र प्राचीनैः मार्गः प्रदर्शितः विद्यते। यदि मार्गं परित्यज्य वयं गच्छामः अध्ययनार्थं, तर्हि अधःपतनम् अवश्यं भवति। तदर्थं योऽयं मार्गः प्राचीनैः प्रदर्शितः, तन्मार्गेणैव तेषां ग्रन्थानाम् अध्ययनम् आवश्यकं, विमर्शनमपि आवश्यकं। नो चेत् विनायकं प्रकुर्वाणः रचयामास वानरम् इति वदन्ति खलु, तद्वत् भवति। यतोहि विशेषतः तत्रापि पुराणानां विषये अनेके तत्र सन्देहाः उत्पद्यन्ते, नैकाः समस्याः तत्र विद्यन्ते। ये पुराण ग्रन्थं पठन्ति अथवा पुराणानि अभ्यसन्ति, तेषाम् अयं सर्वेषाम् अनुभवः एव। अतः पुराणानाम् अध्ययनम् अथवा पुराणानां पठनं श्रवणं वा कथं करणीयम् अस्माभिः, कथं वा तत्र अर्थः स्वीकर्तव्यः इत्यस्मिन् विषये सावधानैः भाव्यं भवति। नो चेत् निश्चित एव अनर्थः। तदर्थं कश्चन प्रसिद्धः श्लोकः विद्यते। भाषात्रयं न जानाति रीतीनां शतमेव च, पुराणार्थं वदन् याति नरकं न अत्र संशयः। पुराण ग्रन्थानाम् अध्ययनाय भगवता वेदव्यासेन कश्चन ग्रन्थः, लक्षणग्रन्थः निर्मितः विद्यते। इदानीं नोपलभ्यते, ग्रन्थः इदानीम् अनुपलब्धः एव। तथापि मध्वाचार्यैः स्वीय महाभारततात्पर्यनिर्णये तस्य ग्रन्थस्य केचन विषयाः उल्लिखिताः सन्ति। पुराणानां लक्षणं कथं भवति, यद्यपि सृष्टि स्थिति संहार इत्यादिकं सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च इत्यादिकं वदन्ति, पुराणं पञ्चलक्षणम् इत्यादिकं वदन्ति, परन्तु पुराणानां स्वभावस्य अध्ययनम् आदौ कर्तव्यम्। पुराणानि कथं प्रवर्तन्ते, कथं विषयान् ज्ञापयन्ति पुराणानि इति आदौ अवगन्तव्यम्। तदेव वैज्ञानिकम् अध्ययनम्। नो चेत् यदि सामान्यतः यदुक्तं तत् तथैव यदि गृह्यते, तर्हि अनर्थ एव। पूर्वापरविरोधः सर्वत्र दृश्यते, सर्वत्र पूर्वापरविरोधः। तथा पुराणानि यदि भवन्तः पश्यन्ति, एकत्र एक कथा एकविधा भवति, अपरत्र अन्यविधा भवति। तदर्थं पंडिताः बहु प्रयतन्ते। किमिति? कल्पभेदेन कथानां योजनं भवति। तत्र क्वचित् क्लेशः अस्ति, कथञ्चित् कल्पभेदेन तत्र कथानां योजनं शक्यते। सर्वत्र एवमेव चेत् किमर्थं तथा वक्तव्यमासीत्? जनानां सन्देह जननमेव लक्ष्यं वा भगवतः वेदव्यासस्य खलु? तर्हि
पुराण ग्रंथेषु वैशिष्ट्यं किमपि विद्यते तस्य आविष्करणं शङ्कराचार्यैः विहितं। तदर्थमेव अयं प्रसिद्धः श्लोकः भाषात्रयं न जानाति। पुराणेषु भाषात्रैविध्यं तत्र तिस्रः भाषाः काः इति अवगन्तव्यम्। अनन्तरं सप्तभेदाः सन्ति। व्यत्यासः प्रातिलोम्यं, गोमूत्री, प्रखसः, उक्षणः, सुधुरः, साधु, एवं सप्तभेदाः अपि सन्ति। तथैव शतं रीतयः अपि सन्ति। रीतीनां शतमेव च। पुराण एतत् सर्वम् अज्ञात्वा यदि पुराणानाम् अर्थं वदति तर्हि सः नरकमेव गच्छति। अतः पुराणानाम् अर्थनिरूपण संदर्भे पुराण प्रवचनकारैः सावधानैः भाव्यम्। अत्यन्तम् उत्तमः विमर्शकः एव पुराणं वक्तुं शक्नोति, पुराण प्रवचनं कर्तुं शक्नोति। परन्तु अस्माकं भारतीय विद्यापरम्परायां कथमस्ति, सः पुराण प्रवचनं करोति, सः न शास्त्रपण्डितः इत्यादि भावना विद्यते। सा च भावना अत्यन्तम् अयुक्ता। प्रायः इदानीं सर्वत्रापि देशे वयं पश्यामः, भागवतपुराणस्य यथा प्राशस्त्यं विद्यते न तादृशं प्राशस्त्यम् अन्येषां पुराणानां दृश्यते। कुत्र वा स्कान्दपुराणस्य कथाश्रवणम् इति प्रचलति, सर्वत्रापि भागवतपुराणस्य, महाभारतस्य अथवा रामायणस्य खलु। अस्माकं भारतीय परंपरायाम् इदानीमपि यत् दृश्यते तत् वयं विमर्शनं कुर्मश्चेत् सर्वत्रापि भागवतपुराणस्य अथवा महाभारतस्य नो चेत् रामायणस्य प्रवचनं सर्वत्रापि कथा चलति। स्कान्दपुराणस्य, पद्मपुराणस्य, गरुडपुराणस्य तु कश्चित् मरणं गच्छति चेदेव 10 दिनेषु तदङ्गतया गरुडपुराणस्य तत्रापि प्रेतकाण्डस्य केवलं श्रवणं क्रियते। एवं तद्विहाय गरुडपुराणस्य श्रवणपद्धतिः विद्यते मरणसन्दर्भे एव। कश्चित् गृहे मृतश्चेत् अन्ये सर्वेपि तदा गरुडपुराणस्य प्रेतकाण्डभागं शृण्वन्ति, तावदेव। अन्येषां पुराणानां वाचनं वा प्रवचनं वा कुत्रापि कदापि न भवति। केवलम् अध्ययनार्थम् एव तेषाम् उपयोगः यः इच्छति स एव करोति, नो चेत् नैव। परन्तु भागवतपुराणस्य संप्रदाये प्रवचनपद्धतिः अपि विद्यते, कथाश्रवणपद्धतिरपि, पारायणपद्धतिरपि। अतः भागवतपुराणं प्रायः पुराणान्तरापेक्षया परिशुद्धं विद्यते। भागवतपुराणस्य स्वरूपं परिशुद्धम् अद्यापि विद्यते। किमर्थं? परम्परायां तस्य पुराणस्य प्रवचनं पारायणम् अद्यापि विद्यते इति कृत्वा। परन्तु अन्येषां पुराणानां कथा भिन्ना एव अस्ति। न कोऽपि पण्डितः पुराणानि स्पृशत्यपि। न्यायव्याकरणादि अध्ययने सर्वेपि समर्थाः, परन्तु ते पुराणानि न स्पृशन्ति कदाचित्। पुराणमित्युक्ते किमपि नास्ति भोः पुराणं, सः किमपि पुराणं वदति शृणोतु इति।
तथा तद्विषये निकृष्टभावः आसीत् पण्डितेषु। अतः एव प्रायः पुराणानि कलुषितानि सञ्जातानि। पोल्यूशन् इति वदामः खलु, एयर पोल्यूशन् अस्ति, वाटर पोल्यूशन् अस्ति, तद्वत् ग्रन्थानामपि पोल्यूशन्, प्रदूषणं, ग्रन्थप्रदूषणं, पुराणानां दूषणं जातं। पुराणेषु अनेक विषयाः प्रक्षिप्ताः केचन सन्ति, तत्र विद्यमानविषयाः निष्कासिताः अपि केचन सन्ति, क्वचित् अन्यथा निरूपिताः विषयाः सन्ति इत्यादि विचारान् 12 शतमाने मध्वाचार्याः प्रतिपादितवन्तः। ते स्वकीय महाभारत तात्पर्य निर्णय ग्रन्थे वदन्ति, क्वचित् ग्रन्थान् प्रक्षिपन् क्वचित् अन्तरितानपि कुर्युः क्वचिच्च व्यत्यासं प्रमादात् क्वचिदन्यथा। एवं ग्रन्थेषु प्रक्षेपः सञ्जातः। नाम पुराणेषु भगवता वेदव्यासेन यः विषयः न लिखितः तादृशविषयः तत्र आनीय योजितः अन्यैः। अभिनव वेदव्यासाः बहवः पंडिताः। इदानीं वयं पश्यामः, अस्माकं ग्रामे देवस्थानं विद्यते अथवा पुष्करिणी विद्यते, तस्याः वर्णनम् अथवा देवस्थानस्य वर्णनं पुराणे भवेत्। अस्माकम् इदं स्थानं पौराणिकं भवेत्, स्थानं पुराणे वर्णितं स्यात् इति मत्वा बहुभिः अभिमानेन किं कृतं, लोकाः तत्र योजिताः विरचयन्। लोकानां रचनं तु साधारणपण्डितः अपि कर्तुं शक्नोति। तत्र दोषपूरिताः श्लोकाः अपि बहवः दृश्यन्ते पुराणेषु इदानीं। किमर्थं तत्सर्वं जातम् इत्युक्ते इदमेव कारणम्। केचन स्वक्षेत्र अभिमानेन, केचन स्वदर्शन अभिमानेन, स्वदर्शनं नाम स्वाभिमत दर्शन अभिमानेन श्लोकान् रचयित्वा तत्र नियोजितवन्तः। तदेव उच्यते प्रक्षेपः। प्रक्षेपः यदि प्रक्षेपः क्रियते तर्हि निष्कासनमपि भवेत् खलु। यदि तैः श्लोकैः एतान् श्लोकान् योजयामः श्लोकसंख्या वर्धते, परन्तु पुराणेषु प्रत्येकस्यापि पुराणस्य श्लोकसंख्या निर्दिष्टा विद्यते। ततः यदि संख्या अधिका भवति तत्र एते विषयाः योजिताः इति ज्ञातुं शक्यते। अतः किं कृतं, विद्यमानश्लोकानां निष्कासनं कृतम्, अविद्यमानश्लोकानां योजनं च कृतम्। एवं क्वचित् ग्रन्थान् प्रक्षिपन्ति, क्वचित् अन्तरितानपि, अन्तरीकरणं नाम निष्कासनं, कुर्युः क्वचिच्च व्यत्यासम्। अपि च क्वचित् किं कुर्वन्ति, स्वीय दर्शन अभिमानेन। यदि पुराणे अस्माकं दर्शनं खण्डितं स्यात् तत् अस्माकं न रोचते। अतः किं करणीयं, तत्र परिवर्तनं करणीयं, शब्दानां परिवर्तनं तत्र। एवं स्वकीयदर्शनस्य प्रामाणिकतां सम्पादयितुं बहुभिः दुरभिमानेन पुराणस्थशब्दानां परिष्करणं कृतम्। एवं कुर्युः क्वचिच्च व्यत्यासम् प्रमादात् क्वचिदन्यथा। कदाचित् किं भवति, कश्चन शब्दः विद्यते, तस्य शब्दस्य अर्थः नावगतः,
तदा किं कुर्वन्ति अन्यं शब्दं तत्र योजयति अन्यत् पदं तत्र योजयति यथा श्लोकस्य अर्थः सुगमः स्यात् तथा कर्तुं किं कुर्वन्ति जनाः पंडिताः यत्र क्वचित् केचन शब्दाः नाम ताडग्रन्थेषु भवन्तः जानन्ति ताडग्रन्थानां सम्पादनं तथा सुलभं न भवति तत्र बहवः क्लेशाः समुत्पद्यन्ते कदाचित् कीटदष्टभागः स्यात् कदाचित् अस्पष्टलिपिः स्यात् तदा किं कुर्वन्ति पंडिताः किमपि पदं तत्र योजयित्वा श्लोकं पूरयन्ति तावदेव श्लोकपूरणम् अस्माकम् अभिप्रेतः अतः कथञ्चित् श्लोकं पूरयामः इति विचिन्त्य प्रमादात् अज्ञानवशात् अज्ञात्वा ते किं कुर्वन्ति पदानां परिवर्तनं वा नूतनपदानां योजनं वा कुर्वन्ति एवं ग्रन्थाः सर्वेपि प्रदूषिताः कोट्यंशोऽपि न विद्यते इति मध्वाचार्यैः 12 शतमाने तस्मिन् काले इदानीं तु इतोपि अस्माकं दुरवस्था अतः पुराणेषु न केवलम् एतत् पुराणानि अधिकृत्य उक्तं मध्वाचार्यैः प्रायः शास्त्रग्रन्थानां प्रदूषणं तस्मिन् काले तथा आसीत् अतः आचार्यैः तदुक्तं विशेषतः पुराणेषु कुतः पंडितानाम् अध्ययनपरम्परायां पुराणानि नागतानि तत्र अत्यन्तं परिशुद्धं पुराणं नाम परंपरायाम् आगतं भवति तत् श्रीमद्भागवतपुराणमेव तत्रापि भागवतपुराणस्य इतोपि अन्यदपि वैशिष्ट्यं वर्तते किं तत् भगवता वेदव्यासेन तावत् 18 पुराणानि रचितानि इति तु प्रसिद्धः विषयः जानन्त्येव भवन्तः 18 पुराणेषु अपि भागवतपुराणस्य विद्यते अत्यन्तं महत्त्वम् यतोहि श्रीमद्भागवते एव तद्विषये वर्णनं विद्यते तत्र श्लोकः भवति अयं गुरुक्रमस्याखिल धर्मगुप्तये समाधिनानुस्मरयद्विचेष्टितम् इति भगवान् वेदव्यासः कदाचित् अत्यन्तं दुःखित इव तो दुःखित इव सः कुत्रचित् नदीतीरे आसन्नः आसीत् भगवान् वेदव्यासः तस्मिन् सन्दर्भे तत्र नारदमुनिः समागतः भगवन्तं वेदव्यासं दृष्ट्वा किमर्थं चिन्ताक्रान्त इव दृश्यते भवान् इति भगवन्तं वेदव्यासं पृच्छति नारदमुनिः तदा भगवान् वेदव्यासः वदति भोः किमिति न जाने मया तु अवतरणस्य यत् लक्ष्यमासीत् तत्सर्वमपि इदानीं सम्पादितं तथापि नात्मा परितुष्यते यद्यत् कर्तव्यं तत्सर्वं कृतं तथापि न आत्मा परितुष्यते मम तृप्तिः नास्ति किमपि न कृतमिव भाति मम इति स्वमनसि विद्यमानं सन्देहं प्रकाशयति तदा नारदेन उक्तम् एतत् गुरुक्रमस्याखिल धर्मगुप्तये समाधिनानुस्मरयद्विचेष्टितम् ओहो वांस्तु सर्वज्ञः सर्वं जानाति तथापि
नटनां करोति। किमपि न जानाति इव भवान् नाटकं करोति। तथापि अहं वदामि किमिति, भवतः मनसि अतृप्तिरस्ति खलु, अतृप्तेः कारणम् इदमेव। किम् इत्युक्ते सर्वाणि वेदोद्धारः कृतः, महाभारतस्य निर्माणं कृतं, ब्रह्मसूत्राणामपि निर्माणं कृतं वेदार्थनिर्णयाय। तथापि भवता यत् कर्तव्यमासीत् तत् न कृतं। तत् किम् इत्युक्ते, भगवतः विष्णोः महिम्नां वर्णनं कर्तव्यं केवलम्। अन्यत्र सर्वत्र न कृतं वा तर्हि इत्युक्ते कृतं। महाभारतेऽपि वर्णनं विद्यते, भगवतः महिम्नां वर्णनं विद्यते तत्र। तथापि तदेव केवलं नास्ति, तदेव प्रधानतया नास्ति तत्र। यतो हि भवन्तः जानन्ति, मन्वादि केचित् ब्रुवते आस्तिकादि तथा परे तथोपरि च राज्यन्ये इति महाभारतस्य नैके अर्थाः सन्ति। अतः महाभारतं वयं पठामश्चेत् तत्र श्रीकृष्णस्य महिमा एव अवगम्यते इति नियमः नास्ति। अन्येपि विचाराः तत्र अनेके विद्यन्ते। अतः भगवतः महिम्नां वर्णनं तत्र विद्यमानमपि अविद्यमानमिव भाति। तदर्थं केवलं गुरुक्रमस्य अखिलधर्ममुक्तये भगवता निर्दिष्टानां, भगवता प्रदर्शितानां धर्माणां संरक्षणाय, भगवन् महिम्नां वर्णनाय केवलं विशिष्टः कश्चन ग्रन्थः निर्मेयः भवता इति मुनिना नारदेन संसूचितः आसीत् वेदव्यासः। तदा भगवता वेदव्यासेन समाधिना इत्युक्तम्। समाधिना अनुस्मर। समाधिः इत्युक्ते सा एव भाषा भवति काचित्। पुराणेषु विद्यमाना भाषा, विद्यमानासु तिसृषु भाषासु प्रधाना भाषा भवति समाधि भाषा। तया भाषया ग्रन्थस्य, श्रीमद्भागवत पुराणस्य ग्रथनं भवेत् इति नारद मुनिना संसूचितः भगवान् वेदव्यासः। तत्सूचनानुसारं निर्मितम् इदं पुराणं भवति श्रीमद्भागवत पुराणम्। इदानीं भवतां मनसि संशयः आगच्छति। कः संशयः इत्युक्ते, ते समाधिनानुस्मरयद्विचेष्टितम् इत्युक्तं खलु। समाधि भाषा इति मया उक्तं। का सा भाषा? किं संस्कृत भाषा वा, आंग्ल भाषा वा, अन्या कापि भाषा वा इत्युक्ते तत्र मनसि सन्देहः जायते। तर्हि समाधि भाषा नाम का? तर्हि अन्याः भाषाः काः सन्ति? समाधि भाषां विना अन्यापि भाषा स्यात् खलु। तदैव समाधिनानुस्मर इति वक्तुं शक्यते। अन्यया भाषया मा वदतु, समाधि भाषया वदतु इत्युक्ते अन्या भाषा अस्ति इत्येव अर्थः। तर्हि सा भाषा का? अन्या भाषा। ते तिस्रः तत्र भाषाः सन्ति। समाधि भाषा, दर्शन भाषा एवं गुह्य भाषा इति तिस्रः भाषाः भवन्ति। समाधि भाषा नाम यत्र विष्णोः माहात्म्यं, सर्वोत्तमत्वं, गुणपूर्णत्वं,
निर्दोषत्वं स्पष्टतया निस्संदेहं स्पष्टवचनैः प्रतिपादनं भवति यत्र तत्र भाषा समाधि भाषा इति निर्णयः। समाधि भाषा नाम का यत्र विष्णोः सर्वोत्तमत्वं निर्दोषत्वं महिम्नां वर्णनं साक्षात् भवति। नाम तत्र परोक्षरूपेण कथनं नास्ति, प्रत्यक्षकथनं। विष्णुः सर्वोत्तमः, भगवता कृष्णेन एतादृश लीला प्रदर्शिता, सः सर्वोत्तमः। यथा भगवद्गीतायां वयं शृणुमः किमिति, द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। स्पष्टतया तत्र संदेहः कस्यापि न भवति। परन्तु कृष्णः शिवम् आराधयितुं पर्वतं गतवान् इत्यादिकमपि वर्णते पुराणेषु। शिवमुद्दिश्य तपः कृतवान् भगवान् श्रीकृष्णः पुत्र संतान प्राप्त्यर्थम् इत्यादिकं वर्ण्यते चेत् तदा सन्देहः समुत्पद्यते, किं कृष्णः सर्वोत्तमः उत रुद्रः इति। एवं क्वचित् रुद्रस्य सर्वोत्तमत्वं, क्वचित् चतुर्मुखस्य सर्वोत्तमत्वं, क्वचित् कृष्णस्य सर्वोत्तमत्वं, अन्यत्र कुत्रचित् इन्द्रस्य, अपरत्र स्कन्दस्य। एवं पुराणेषु बहुत्र बहुधा कथानां वर्णनं दृश्यते। तदा अस्माकं मनसि सन्देहः जायते, को वा सर्वोत्तमः, कथं निर्णयः कर्तव्यः। सर्वोत्तमश्चेत् एकः एव भवितुम् अर्हति, अनेके सर्वोत्तमाः न भवन्ति। कुतः? ते सर्वोत्तमः कथं भवन्ति? अनेके सर्वोत्तमाः भवन्ति चेत् तर्हि कः सर्वोत्तमः? सोऽपि उत्तमः, सोऽपि उत्तमः, सोऽपि उत्तमः। अरे सर्वोत्तमः इत्युक्ते एकः कश्चन भवेत्, तर्हि कः इति सन्देहः आगच्छति। यदि अनेके सर्वोत्तमाः सन्ति इति पुराणानि कथयन्ति तर्हि पुराणानि प्रमाणं भवितुं नार्हन्ति। पुराणानि सर्वाणि अपि अप्रमाणानि स्युः। क्रियते वा? न, पुराणानि प्रमाणानि एव, भगवता वेदव्यासेन संरचितानि। अतः तेषां प्रामाण्यम् अङ्गीकर्तव्यमेव। तर्हि अङ्गीकर्तव्यं चेत् एकस्य कस्यचित् सर्वोत्तमत्वं, गुणपूर्णत्वं, जगतः सृष्टिकर्तृत्वम् इत्यादिकम् एकस्य अङ्गीकर्तव्यं भवति, सः यः कोऽपि वा भवतु। अस्माकं तत्र नास्ति विप्रतिपत्तिः, परन्तु एकस्य भवेत् खलु। सः कः एकः इति प्रश्ने सति एतादृश प्रश्नाः समुद्भवन्ति जनानां मनसि, भक्तानां मनसि। अतः समाधिनानुस्मरयद्विचेष्टितम्, भगवतः महिम्नां वर्णनं साक्षात् प्रत्यक्षरूपेण भवेत्। तदर्थं भगवता वेदव्यासेन समाधि भाषया निर्मितम् इदं पुराणं श्रीमद्भागवत पुराणम्। भागवत पुराणे कस्य सर्वोत्तमत्वम् उक्तं तदनुसारं वयं स्वीकुर्मः। अन्येषां पुराणानां तदनुसारमेव अर्थनिर्णयः कर्तव्यः। अतः भागवत पुराणं विशिष्टं पुराणं भवति। कुतः? समाधि भाषया अत्र वर्णनं, भगवतः महिम्नां वर्णनम् अत्र विहितमस्ति। अतः श्रीमद्भागवत पुराणस्य महत्त्वम् अधिकम्। अस्तु, तर्हि अन्या भाषा अस्ति खलु। समाधि भाषा नाम अवगत, दर्शन भाषा, गुह्य भाषा इत्यपि अस्ति खलु।
तर्हि दर्शनभाषा नाम का, गुह्यभाषा नाम का इति किञ्चित् ज्ञातुं प्रयत्नं कुर्मः वयं। तत्र दर्शनभाषा इत्युक्ते तत्र दर्शनभाषायामपि द्वैविध्यं भवति। परदर्शनभाषा, लोकदर्शनभाषा इति। दर्शनभाषा द्विविधा भवति, परदर्शनभाषा, लोकदर्शनभाषा। भवन्तः सर्वेपि जानन्ति, रामः, भगवान् पुराणपुरुषोत्तमः श्रीरामः साक्षात् नारायणस्य अवतारभूतः भवति। श्रीमन्नारायणः सर्वं जानाति। तस्य कुत्रापि अज्ञानं भवति वा? तस्य कदापि अज्ञानं भवति वा? दुःखं भवति वा? नैव। सः सर्वोत्तमः, सर्वशक्तः, सर्वज्ञः इति स्वयं वेदः एव वदति। तथापि यदा सः रामरूपेण आसीत् तदा तस्य सीतावियोगेन दुःखं जातं, पितृवियोगेन दुःखं जातं, शत्रुभिः अस्त्रप्रयोगेण सः बद्धः आसीत्, मूर्छितः आसीत् रामः। तर्हि एतादृश प्रसंगाः श्रूयन्ते रामायणादिषु। तत्तु दृष्टमेव सर्वैः। तत्र ये जनाः तदानीन्तनकाले आसन्, सीतावियोगेन रामः दुःखितः विद्यते इति तदानीन्तनजनैः दृष्ट्वा दर्शनेन तत् अनुभूतं, साक्षात्कृतमस्ति। तथैव वर्णनं तत्र कृतं रामायणादिषु। सीतावियोगेन रामस्य दुःखम् आसीत्, सः रोदनं कृतवान्, पितृवियोगेन सः दुःखितः आसीत् इत्यादिकं तदानीन्तनजनाः ये आसन् तेषां दर्शनं तत्। भगवान् तथा दर्शयति। मर्त्यावतारस्तु इह मर्त्यशिक्षणम्। भगवान् मर्त्यरूपेण अवतरति चेत् मनुजैः, मनुष्यैः कथं वर्तितव्यम् इति दर्शयितुमेव भगवान् तथा करोति। जीवनं कथम् अस्माभिः निर्वहणीयम् इति दर्शयितुं भगवान् तथा आचरति। सीतावियोगः जातः, पत्नीवियोगेन दुःखं भवति, तत्तु सहजम् इति कृत्वा भगवान् मनुष्यैः कथं वर्तितव्यम्, कथं वर्णाश्रम धर्म परिपालनं कर्तव्यम् इति दर्शयितुमेव भगवान् लीलया तत्सर्वं प्रदर्शयति। तदानीन्तनजनैः तत्सर्वं दृष्टम्। अतः जनानां दर्शनम् अनुसृत्य या कथा निरूपिता सा कथा दर्शनभाषया निरूपिता। लोकदर्शनभाषा। लोकः नाम जनः, जनैः यद्दृष्टं तथैव वर्णितं। तत्र जनैः यद्दृष्टं तथैव वर्णितं तत्र। अतः रामः दुःखितः, रामः मूर्छितः, पितृवियोगेन दुःखितः आसीत्। सीता कुत्र गता इति सः न जानाति स्म, सर्वज्ञोऽपि। अतः सुग्रीवं प्रार्थितवान्, सुग्रीवेण साकं मैत्रीं सम्पादितवान् इत्यादि रीत्या तत्र वर्णनं क्रियते। तत्तु लोकदर्शनभाषा तत्र भवति, लोकदर्शनभाषा। अपि च परदर्शनभाषा भवति। यथा मया पूर्वमुक्तं, श्रीकृष्णः पुत्रप्राप्त्यर्थं शिवमुद्दिश्य तपः कृतवान् इति कथा भवति। अस्त्येव कथा,
सा कथा मिथ्या नैव, परन्तु सा कथा परदर्शन भाषया उक्ता। नाम परस्मिन् दर्शने शिवस्य सर्वोत्तमत्वं तत्र प्रतिपादितं विद्यते। भगवान् यद्यपि तथा लीलां प्रदर्शयति, शिवमुद्दिश्य प्रार्थनां सः कृतवान् इतीव सः करोति, परन्तु पुराणे तत् न उल्लिखितं। किमिति? यद्यपि श्रीकृष्णः सर्वोत्तमः, तथापि लोकव्यवहारार्थं शिवमुद्दिश्य तपः कृतवान् इति स्पष्टतया न लिख्यते। तत्र तत्र किं कृतं? यथा यथं तत्र श्रीकृष्णः पर्वतं गतवान्, शिवमुद्दिश्य तपः कृतवान्, तेन प्रसादेन तावत् पुत्रम् अवाप इति कथा निरूप्यते, तावदेव। परन्तु कथायाः आन्तर्यं किम् इति तत्र निरूपणं न क्रियते। अतः परदर्शन भाषा तत्र विद्यते इति मन्तव्यं। नाम शिव सर्वोत्तमत्वम् अन्यत्र पाशुपतादिशास्त्रेषु वयं द्रष्टुं शक्नुमः। अतः शिव सर्वोत्तमत्वं तत्र विद्यते, तदनुसारेण इयं कथा निरूपिता इति कृत्वा तत्र भाषा भवति परदर्शन भाषा। एवं लोकदर्शन भाषा, परदर्शन भाषा इति दर्शन भाषा भवति द्विविधा। अनन्तरं भवति गुह्य भाषा। इदानीं सैनिकाः कोड वर्ड्स इति यूस् कुर्वन्ति। तत्र कोड वर्ड्स भवति, तेषां मध्ये यद् भाषणं भवति तस्य अर्थं ज्ञातुं वयं न शक्नुमः। कुतः? तत्र कमपि अर्थं प्रतिपादयितुं तैः कोड वर्ड्स उपयुज्यन्ते। यथा ब्लू स्टार इत्यादिकं किमपि तत्र भवति। स्टार इत्यस्य अर्थः अन्यः एव भवति, ब्लू इत्यस्य अर्थः अन्यः भवति, ब्लैक इत्यस्य अर्थः अन्यः एव भवति। एवं विभिन्न अर्थेषु तत्र शब्दानां प्रयोगः भवति। आपाततः शब्दानां दर्शने अर्थः नैव प्रतीयते। आपाततः शब्दानां श्रवणेन अथवा पठनेन दर्शनेन कोऽपि अर्थः न प्रतिभाति, विरुद्धार्थ एव प्रतिभाति। तथा महाभारते एकः श्लोकः विद्यते, अट्टशूलाः जनपदाः शिवशूला द्विजातयः प्रमदाः केशशूलिन्यः इति अस्ति। नाम कलियुगस्य वर्णनं तत्र कृतं विद्यते। अट्टशूलाः जनपदाः शिवशूलाः द्विजातयः प्रमदाः केशशूलिन्यः। किं शूल इत्युक्ते कः अर्थः? वेदना इति वा, अथवा त्रिशूलं नाम अत्यन्तं तीक्ष्ण अग्रभागयुक्तम् आयुधम् इति वक्तुं शक्यते। तर्हि शूलशब्दस्य अर्थः कः? अट्टशूलाः जनपदाः। अट्टं नाम किं? शूल इत्यस्य अर्थः कः? शिवशूलाः, शिवशूल त्रिशूल, शिवस्य शूलं, शिवशूला द्विजातयः ब्राह्मणाः। किं कः अर्थः? न कोऽपि सम्बन्धः प्रतीयते। प्रमदाः केशशूलिन्यः इत्यस्य अर्थः कः? नैव न ज्ञायते। अतः तत्र यद्यपि गुह्यभाषा विद्यते, आपाततः दर्शनेन कोऽपि अर्थः न प्रतीयते, परन्तु अन्तः प्रविशामश्चेत् तदा कश्चन अर्थः तस्यापि विद्यते। अट्टमन्नम् इत्यादि। अट्टशब्दस्य अन्नम् इत्यर्थः। शूला नाम क्रयविक्रयणं, विक्रयणम् इत्यर्थः। तर्हि अन्नविक्रयणं कुर्वन्ति जनाः कलियुगे। कलियुगे होटेल्स् इदानीं बहु भवन्ति। प्रायः सर्वेपि पट्टणेषु इदानीं होटेल् आश्रित्यैव जीवनं यापयन्ति।
अट्टशूलाः जनपदाः अनन्तरं शिवशूलाः शिवं नाम शास्त्रम् इत्यर्थः वेदादिशास्त्रम् इत्यर्थः वेदादिशास्त्रं विक्रीय जीवनं यापयन्ति ब्राह्मणाः प्रमदाः केशशूलिन्यः प्रमदाः स्त्रियः केशशूलिन्यः केशं कर्तनं कृत्वा व्यापारं कुर्वन्ति कलियुगे इति एवं केश विक्रयणं भवति शास्त्र विक्रयणं भवति अन्न विक्रयणं भवति कलियुगे इति कलियुगस्य स्वरूपं वर्णयितुं महाभारते उक्तः अयं श्लोकः आपाततः अस्य श्लोकस्य अर्थः नवगम्यते परन्तु अन्तः प्रविशामश्चेत् तदैव ज्ञातुं शक्यते तस्य श्लोकस्य अर्थः कः इति एवं तिस्रः भाषाः तत्र विद्यन्ते पुराणेषु एवं भाषात्रयं न जानाति चेत् सप्तभेदाः अपि सन्ति व्यत्यासः प्रातिलोम्यं गोमूत्री प्रघसस्तथा इत्यादिकम् उक्तं खलु तद्विषयेपि बहु तत्र अध्ययनं कर्तव्यं भवति व्यत्यासः नाम यत्र अर्जुन इति वक्तव्यं तत्र भीम इति वदति कदाचित् महाभारतं यत्र भीम इति वक्तव्यमासीत् तत्र अर्जुन इति वदति एवं तत्र नामव्यत्यासः क्वचित् नामव्यत्यासः क्वचित् स्थलव्यत्यासः कुरुक्षेत्रे संग्रामः आसीत् इति वक्तव्यं परन्तु अन्यत्र कुत्रापि वदति पुराणं तदा अस्माभिः किं चिन्तनीयं प्रसिद्धकथा नाम विस्तरेण यत्र कथा निरूपिता तत्रोक्ता ग्राह्याः विषयाः तत्र ये विषयाः उक्ताः विस्तरेण यत्र इदानीं कृष्णकथामिव स्वीकुर्वन्तु विस्तरेण कृष्णकथा यत्र प्रतिपादिता तत्र कृष्णविषये यदुक्तमस्ति तत् सत्यं यत्र संक्षेपेण कृष्णकथा आगता तत्र कदाचित् व्यत्यासः भवति अन्यथैव सा कथा उच्यते परन्तु तत्र संक्षेपेण उक्ता अतः संक्षेपेण कथनकाले कदाचित् व्यत्यासः भवति तत्प्रमाणं नैव विस्तरेण यत्र कथा निरूपिता तत्रैव ये विषयाः उक्ताः ते विषयाः प्रमाणत्वेन ग्राह्याः इति व्यत्यासः अस्ति प्रातिलोम्यम् अस्ति गोमूत्री नाम तथैव गोमूत्र नाम गावः यदि गच्छन्तः मूत्रविसर्जनं कुर्वन्ति तर्हि किं भवति तत्र वक्रतया तत्र मूत्रपातः भवति तद्वत् इदानीं महाभारतकथामेव भवन्तः पश्यन्तु अनुस्यूततया तत्र कृष्णकथा न विद्यते कृष्णस्य महिमा तत्र अनुस्यूततया न वर्ण्यते मध्ये मध्ये विभिन्नाः कथाः आगच्छन्ति अस्माभिः लिङ्क् कर्तव्यं भवति सम्पर्कः साधनीयः तत्र सम्बन्धः कल्पनीयः भवति एवं कथासु किं भवति दीर्घकथासु महाभारतादिकथासु वक्रतया कथाः गच्छन्ति एकस्य अवान्तरकथाः विभिन्नाः भवन्ति अतः एवं व्यत्यासः प्रातिलोम्यं गोमूत्री एवं तत्र वक्तव्यं बहु अस्ति परन्तु समयः नास्ति अस्माकं प्रदत्तः समयः प्रायः समाप्तः इति मन्ये प्रधानतया एतत्तु अस्माभिः अवगन्तव्यम् इदानीं बहुत्र अनेके कोलाहलाः भवन्ति पुराणकथाः स्वीकृत्य केचन बहु वाग्युद्धं कुर्वन्ति परन्तु तत्सर्वं न समीचीनम् आदौ पुराणानां स्वरूपं किं पुराणानाम् अर्थः कथं निर्णीयः तत्रापि केचन पुराणाः अत्यन्तं कलुषिताः सन्ति अतः
ये विषयाः अत्यन्तं प्रामाणिकाः प्रसिद्धाः सन्ति ते एव स्वीकर्तव्याः। यत्र विवादः आगच्छति तादृशविषयाणां निर्णयं कर्तुं वयं न शक्नुमः। पुराणानि तत्र न प्रमाणानि भवन्ति। तादृशविषयेषु यत्र स्पष्टता अस्ति ते एव विषयाः यथा यथम् अस्माभिः स्वीकर्तव्याः। तादृशपुराणेषु अत्यन्तं वैशिष्ट्यं विद्यते। प्रथमं स्थानम् आद्यस्थानं भवति पुराण राज इत्येव नाम भवति भागवतस्य। अतः श्रीमद्भागवतपुराणम् अत्यन्तं श्रेष्ठं समाधिभाषया प्रतिपादितं पुराणम् इति कृत्वा तस्य पुराणस्य महत्त्वं विद्यते। तदनुसृत्य अन्येषां पुराणानां प्रामाण्यं भवति, अर्थनिर्णयः भवति, तत्र विद्यमानाः विषयाः ग्राह्याः भवन्ति इति उक्त्वा महा श्रीमद्भागवतपुराणस्य अवर्षं यावत् प्रवचनम् इतः परं भवन्तः सर्वे शृण्वन्ति। भवतां सर्वेषामपि भगवतः वेदव्यासस्य अनुग्रहः भवतु। तादृश अवकाशं कल्पितवन्तः आचार्याः धनञ्जयाचार्याः अपि संस्कृतभारती उत्तरक्षेत्रस्य कार्यकर्तारः, तेषां सर्वेषामपि पुनः एकवारं कृतज्ञतां विनिवेद्य विरमामि। अद्य आदरणीयैः नारायण पूजार महोदयवर्यैः विशिष्टाः अंशाः निरूपिताः। येषां पठनेन अध्ययनेन च अस्माकं पौराणिकी दृष्टिः अन्यादृशा भवति। एतावत्पर्यन्तं पुराणानाम् अध्ययनं कथं वा अस्माभिः कृतम् इति न जानीमः, किन्तु अद्य प्रभृति तर्हि पुराणानि कथं वा अध्येयानि अस्माभिः इति सम्यक् मार्गदर्शनं कृतवन्तः। यतः पुराणेषु आचार्यैः उक्तरीत्या विभिन्नाः कथाः श्रूयन्ते, तर्हि तासां कथानां कथं वा योजनं कर्तव्यम् इति तु वयं न जानीमः। तर्हि तत्र प्रक्षेपः अस्ति। प्रक्षेपः अस्ति चेत् एवमेव अयं प्रक्षेपः इति वक्तुं न शक्यते। प्रक्षेपविषयेपि किञ्चित् पुराणं प्रमाणं वक्तव्यं भवति। तर्हि प्रक्षेपाः प्रमादाः एवं रीत्या अनेके अंशाः तत्र पुराणानाम् अध्ययने आवश्यकाः। एतैर्विना यदि पुराणानाम् अध्ययनं क्रियते तर्हि चन्दमामकथाः एव भवन्ति सर्वाः अपि कथाः, न तत्र किमपि वैशिष्ट्यम् अस्माभिः उपलब्धं भवति इति सम्यक् मार्गदर्शनं कृतवन्तः नारायणपूजार महोदयवर्याः। तेषाम् अमूल्यं समयम् अस्माकं कृते व्ययीकृतवन्तः इति कारणेन तेषां चरणनलिनयोः साष्टाङ्गपातं प्रणमामि। उभयोः संस्थयोः पक्षतः कार्तज्ञं विनिवेदयामि। सर्वेषां श्रोतॄणां च पक्षतः अहं कार्तज्ञं विनिवेदयामि। भवन्तः सर्वे श्रोतारः एतावत्पर्यन्तम् अत्र समुपस्थिताः भवतां समेषामपि अहं कार्तज्ञं विनिवेदयामि। पुनः श्वः 7:00 वयं मिलामः। प्रथमसत्रस्य अन्तिमं दिनं वयं सर्वे मिलित्वा पुनः श्रीमद्भागवतस्य अनुसन्धानं कुर्मः। सर्वेपि मनसि कुर्वन्तु, अग्रे अस्माभिः प्रकाश्यमानस्य ग्रन्थरत्नस्य विषये तत्र भवतां विशिष्टाः विमर्शात्मकाः लेखाः तत्र भवेयुः। तत्तादृशप्रयत्नः सर्वैरपि अत्रस्थैः श्रोतृभिः विधेयः। यतः अत्र बहवः अहं जानामि, ते सर्वेपि यत्र कुत्रापि महाविद्यालयेषु वा विश्वविद्यालयेषु वा सहायकप्राध्यापकरूपेण सहाचार्यरूपेण कार्यं कुर्वाणाः विराजन्ते। तर्हि तेषाम् अतिक्लेशदायकः विषयः अयं न भवति। अतः कारणेन अहं वदामि, भवतां समेषामपि विमर्शपूर्णाः लेखाः तत्र भवेयुश्चेत् तत्तादृशस्य ग्रन्थरत्नस्य महत्त्वं वर्धेत। भवन्तः सर्वेपि प्रयतन्तान् नाम इति विनिवेद्य
पुनः आचार्यवर्यस्य चरणनलिनयोः साष्टाङ्गपादं प्रणिपत्य अद्यतनम् इमं कार्यक्रमम् अहं समापयामि। सर्वेभ्यः नमस्काराः, भूरिशः कृतज्ञताः।